दशमकक्ष्यायाः मणिकासंस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं चतुर्थाध्यायस्य प्रथमभागं पठामः। अस्मिन् भागे वयं तव्यत्प्रत्ययम् अनीयर्प्रत्ययं च पठामः। अधुना एतानि पदानि पश्यामः। पठितव्यं, पठनीयं, खादितव्यं, खादनीयं। पश्यन्तु, अत्र एतेषु रूपेषु कश्चन भेदः अस्ति। पठितव्यं, खादितव्यम् इत्यनयोः पदयोः अन्ते तव्यम् इति दृश्यते खलु। एतत् तव्यम् इति पदं तव्यत् प्रत्ययस्य अस्ति। पठनीयं, खादनीयम् इत्यनयोः पदयोः अन्ते नीयम् इति दृश्यते खलु। एतत् नीयम् इति पदम् अनीयर् प्रत्ययस्य अस्ति। तव्यत्प्रत्ययः अनीयर् प्रत्ययः च हिन्दीभाषायाः चाहिए इत्यर्थं प्रकटयति। वाक्यं यथा मुझे पढ़ना चाहिए। अस्य हिन्दीवाक्यस्य तव्यतन्तं वाक्यं भवति मया पठितव्यम्। अनीयरन्तं वाक्यं भवति मया पठनीयम्। एवमेव उसे फल खाना चाहिए। अस्य संस्कृतं भवति तेन फलं खादितव्यम्, तेन फलं खादनीयम्। अधुना वयं तव्यत् अनीयर् प्रत्ययोः प्रयोगविषये पठामः। प्रथमं तव्यत् प्रत्ययस्य प्रयोगं पठामः। प्रयोगे तव्यत् प्रत्ययस्य तकारस्य लोपः भवति। तकारस्य लोपे कृते सति तव्य इति अवशिष्यते। हलन्तधातोः पश्चात् यदि तव्यत् प्रत्ययः अस्ति तर्हि धातोः प्रत्ययस्य मध्ये इ इति वर्णः अपि आगच्छति। यथा पठ इ तव्या, पठितव्या इति। तव्यत् प्रत्ययस्य रूपाणि त्रिषु लिङ्गेषु भवन्ति। यथा पुल्लिङ्गे पठितव्यः, स्त्रीलिङ्गे पठितव्या, नपुंसकलिङ्गे पठितव्यम् इति। एवमेव खाद धातोः तव्यत्प्रत्ययान्तरूपाणि पुल्लिङ्गे खादितव्यः, स्त्रीलिङ्गे खादितव्या, नपुंसकलिङ्गे खादितव्यम्। गम् धातोः तव्यत्प्रत्ययान्तरूपाणि गन्तव्यः, गन्तव्या, गन्तव्यम्। लिख धातोः तव्यत्प्रत्ययान्तरूपाणि लेखितव्यः, लेखितव्या, लेखितव्यम् इति। अधुना अनीयर् प्रत्ययस्य प्रयोगं पठामः। प्रयोगे अनीयर् प्रत्ययस्य रकारस्य लोपः भवति। रकारस्य लोपे कृते सति अनीय इति अवशिष्यते। धातोः पश्चात् साक्षात् अनीय इति योज्यते। यथा पठ अनीय, पठनीय इति। अनीयर् प्रत्ययस्य रूपाणि अपि त्रिषु लिङ्गेषु भवन्ति। पुल्लिङ्गे पठनीयः, स्त्रीलिङ्गे पठनीया, नपुंसकलिङ्गे पठनीयम् इति। एवमेव खाद धातोः अनीयर् प्रत्ययान्तरूपाणि पुल्लिङ्गे खादनीयः, स्त्रीलिङ्गे खादनीया, नपुंसकलिङ्गे खादनीयम् इति। गम् धातोः अनीयर् प्रत्ययान्तरूपाणि गमनीयः, गमनीया, गमनीयम्। लिख धातोः अनीयर् प्रत्ययान्तरूपाणि
लेखनीयः, लेखनीया, लेखनीयम् इति। अधुना अत्र पश्यामः। एषः अस्माकं पुस्तकालयः अस्ति। अत्र 2 सूचनापट्टे स्तः। वयम् अत्र लिखितान् निर्देशान् पठामः। प्रथमे सूचनापट्टे पुस्तकालये किं किं कर्तव्यम् इति निर्देशः अस्ति। द्वितीये सूचनापट्टे किं न कर्तव्यम् इति निर्देशः अस्ति। अधुना किं कर्तव्यम् इति पठामः। स्यूतादिकं बहिः स्थापयितव्यम्। पुस्तकानि पठित्वा मञ्चके एव त्यक्तव्यानि। पुस्तकालयाध्यक्षस्य अनुमत्या एव पुस्तकानि बहिः नेतव्यानि। समाचारपत्रं पत्रमञ्चके एव पठनीयम् इति। अधुना किं न कर्तव्यम् इति पठामः। यथा कोलाहलः न कर्तव्यः। पुस्तकेषु किमपि न लेखनीयम्। चित्राणि न दूषयितव्यानि। पुस्तकानि बहिः न नेतव्यानि। अधुना एतान् निर्देशान् पठित्वा अधोलिखितानां प्रश्नानाम् उत्तराणि लिखामः। अत्र प्रथमः प्रश्नः अस्ति, स्यूतादिकं कुत्र स्थापयितव्यम्? अस्य प्रश्नस्य उत्तरं प्रथमे सूचनापट्टे पश्यामः। अस्य प्रश्नस्य उत्तरं वर्तते, स्यूतादिकं बहिः स्थापयितव्यम् इति। अत्र स्थापयितव्यम् इति पदे तव्यत् इति प्रत्ययः अस्ति। अग्रिमः प्रश्नः अस्ति, पुस्तकानि कुत्र त्यक्तव्यानि? सूचनापट्टे अस्य उत्तरं किमस्ति? सूचनापट्टे अस्य उत्तरम् अस्ति, पुस्तकानि पठित्वा मञ्चके एव त्यक्तव्यानि इति। अत्र त्यक्तव्यानि इति पदे तव्यत् इति प्रत्ययः अस्ति। अग्रिमः प्रश्नः अस्ति, कस्य अनुमत्या पुस्तकानि बहिः नेतव्यानि? सूचनापट्टे अस्य उत्तरं किमस्ति? सूचनापट्टे अस्य उत्तरम् अस्ति, पुस्तकालयाध्यक्षस्य अनुमत्या एव पुस्तकानि बहिः नेतव्यानि। अत्र नेतव्यानि इति पदे तव्यत् इति प्रत्ययः अस्ति। अधुना अग्रिमं प्रश्नं पृच्छामि। समाचारपत्रं कुत्र पठनीयम्? समाचारपत्रं पत्रमञ्चके एव पठनीयम्। अत्र पठनीयम् इति पदे अनीयर् इति प्रत्ययः अस्ति। अग्रिमः प्रश्नः अस्ति, किं पुस्तकालये कोलाहलः कर्तव्यः? एतस्य प्रश्नस्य उत्तरं द्वितीये सूचनापट्टे अस्ति। कोलाहलः न कर्तव्यः। अत्र कर्तव्यः इति पदे तव्यत् इति प्रत्ययः अस्ति। अग्रिमः प्रश्नः अस्ति, कुत्र किमपि न लेखनीयम्? सूचनापट्टे अस्य उत्तरम् अस्ति, पुस्तकेषु किमपि न लेखनीयम्। अत्र लेखनीयम् इति पदे अनीयर् प्रत्ययः अस्ति। अग्रे प्रश्नं करोमि, कानि न दूषयितव्यानि? सूचनापट्टे अस्य उत्तरम् अस्ति, चित्राणि न दूषयितव्यानि। अत्र दूषयितव्यानि इति पदे तव्यत् इति प्रत्ययः अस्ति। अन्तिमः प्रश्नः अस्ति, पुस्तकानि कुत्र न नेतव्यानि? सूचनापट्टे अस्य उत्तरम् अस्ति, पुस्तकानि बहिः न नेतव्यानि। अत्र नेतव्यानि इति पदे तव्यत्
इति प्रत्ययः अस्ति। ध्यातव्यं यत् तव्यत् अनीयर् प्रत्ययौ कर्मवाच्ये भाववाच्ये वा भवतः। कर्मवाच्यस्य नियमः। कर्मवाच्ये कर्तृपदं तृतीया विभक्तौ, कर्मपदं च प्रथमा विभक्तौ भवति। क्रियायाः लिङ्गं वचनं च प्रथमान्तकर्मपदानुसारमेव भवति। यथा रामेण ग्रामः गन्तव्यः इति। अस्मिन् वाक्ये रामेण इति कर्तरिपदे तृतीया विभक्तिः अस्ति। ग्रामः इति कर्मपदे प्रथमा विभक्तिः अस्ति। कर्मपदस्य यत् लिङ्गं वचनं च भवति तदेव लिङ्गं वचनं च क्रियायाः अपि भवति। ग्रामः इति कर्मपदं पुल्लिङ्गे एकवचने च अस्ति। अतः एव गन्तव्यः इति क्रियापदम् अपि पुल्लिङ्गे एकवचने च अस्ति। एवमेव रामेण ग्रामः गमनीयः। भाववाच्यस्य नियमः। कर्तृपदे तृतीया विभक्तिः भवति। भाववाच्ये तु कर्म न भवति। अतः क्रियापदं सदा नपुंसकलिङ्गस्य एकवचने भवति। यथा मया हसितव्यम्, मया हसनीयम् इति। अत्र मया इति कर्तृपदम् अस्ति। कर्तृपदे तृतीया विभक्तिः अस्ति। हस् इति धातुः अकर्मकः अस्ति। अतः अत्र हसितव्यम् हसनीयम् इत्यनयोः नपुंसकत्वं वर्तते। मित्राणि, उदाहरणार्थं तव्यत्प्रत्ययान्तानि कानिचन वाक्यानि पठामः। रामेण स्वदेशः गन्तव्यः। रामेण लङ्का गन्तव्या। रामेण नगरं गन्तव्यम्। रामेण भवितव्यम् इति। अधुना अनीयर् प्रत्ययान्तानि अपि कानिचन वाक्यानि पठामः। रामेण स्वदेशः गमनीयः। रामेण लङ्का गमनीया। रामेण नगरं गमनीयम्। रामेण भवितव्यम् इति। अधुना अधोलिखितवाक्येषु तृतीयान्तकर्तृपदं प्रथमान्तकर्मपदं च चित्वा दत्तस्थाने लिखामः। अत्र वाक्यानि दत्तानि सन्ति। वाक्येभ्यः तृतीयान्तकर्तृपदं प्रथमान्तकर्मपदं च चित्वा रिक्तस्थाने पूरयामः। यथा बालकैः प्रातः दुग्धं पातव्यम्। अस्मिन् वाक्ये तृतीयान्तकर्तृपदं बालकैः इति वर्तते। अतः रिक्तस्थाने बालकैः इति पदं लिखामः। प्रथमान्तकर्मपदं वर्तते दुग्धम्। अतः दुग्धम् इति पदं रिक्तस्थाने लिखामः। एवमेव अन्येषु वाक्येषु अपि वर्तते त्वया असत्यं न वदितव्यम् इति प्रथमं वाक्यं वर्तते। अस्मिन् वाक्ये तृतीयान्तकर्तृपदम् अस्ति त्वया। अतः रिक्तस्थाने त्वया इति पदं लिखामः। प्रथमान्तकर्मपदम् अस्ति असत्यम्। अतः रिक्तस्थाने असत्यम् इति लिखामः। तेन लेखः लेखितव्यः इति द्वितीयं वाक्यं वर्तते। अस्मिन् वाक्ये तृतीयान्तकर्तृपदं किम्? अस्मिन् वाक्ये तृतीयान्तकर्तृपदम् अस्ति तेन। अतः रिक्तस्थाने तेन इति पदं लिखामः। अत्र प्रथमान्तकर्मपदं किम्? अत्र प्रथमान्तकर्मपदम् अस्ति लेखः इति। अतः लेखः इति पदं रिक्तस्थाने लिखामः।
अस्माभिः पुस्तकानि पठितव्यानि इति तृतीयं वाक्यं वर्तते। अस्मिन् वाक्ये तृतीयान्तकर्तृपदं किम्? अस्मिन् वाक्ये तृतीयान्तकर्तृपदम् अस्ति अस्माभिः इति। अतः रिक्तस्थाने अस्माभिः इति पदं लिखामः। अत्र प्रथमान्तकर्मपदं किम्? अत्र प्रथमान्तकर्मपदम् अस्ति पुस्तकानि इति। अतः पुस्तकानि इति पदं रिक्तस्थाने लिखामः। युवाभ्यां यथाशक्ति प्रयत्नः कर्तव्यः इति चतुर्थं वाक्यं वर्तते। अस्मिन् वाक्ये तृतीयान्तकर्तृपदं किम्? अस्मिन् वाक्ये तृतीयान्तकर्तृपदम् अस्ति युवाभ्याम् इति। अतः रिक्तस्थाने युवाभ्याम् इति पदं लिखामः। अत्र प्रथमान्तकर्मपदं किम्? अत्र प्रथमान्तकर्मपदम् अस्ति प्रयत्नः इति। अतः प्रयत्नः इति पदं रिक्तस्थाने लिखामः। छात्रैः देशस्य रक्षा कर्तव्या इति पञ्चमं वाक्यं वर्तते। अस्मिन् वाक्ये तृतीयान्तकर्तृपदं किम्? अस्मिन् वाक्ये तृतीयान्तकर्तृपदम् अस्ति छात्रैः इति। अतः रिक्तस्थाने छात्रैः इति पदं लिखामः। अत्र प्रथमान्तकर्मपदं किम्? अत्र प्रथमान्तकर्मपदम् अस्ति रक्षा इति। अतः रक्षा इति पदं रिक्तस्थाने लिखामः। जनैः सौन्दर्यमयी सृष्टिः दूषिता न कर्तव्या इति षष्ठं वाक्यं वर्तते। अस्मिन् वाक्ये तृतीयान्तकर्तृपदं किम्? अस्मिन् वाक्ये तृतीयान्तकर्तृपदम् अस्ति जनैः इति। अतः जनैः इति पदं रिक्तस्थाने लिखामः। अत्र प्रथमान्तकर्मपदं किम्? अत्र प्रथमान्तपदानि त्रीणि सन्ति। सौन्दर्यमयी सृष्टिः दूषिता चेति। अतः सौन्दर्यमयी सृष्टिः दूषिता इत्येतानि पदानि रिक्तस्थाने लिखामः। मया परहिताय सर्वस्वं त्यक्तव्यम् इति सप्तमं वाक्यं वर्तते। अस्मिन् वाक्ये तृतीयान्तकर्तृपदं किम्? अस्मिन् वाक्ये तृतीयान्तकर्तृपदम् अस्ति मया इति। अतः रिक्तस्थाने मया इति पदं पूरयामः। अत्र प्रथमान्तकर्मपदं किम्? अत्र प्रथमान्तकर्मपदम् अस्ति सर्वस्वम् इति। अतः सर्वस्वम् इति पदं रिक्तस्थाने लिखामः। युष्माभिः प्रशस्तः मार्गः एव अनुसरणीयः इति अन्तिमं वाक्यं वर्तते। अस्मिन् वाक्ये तृतीयान्तकर्तृपदं किम्? अस्मिन् वाक्ये तृतीयान्तकर्तृपदम् अस्ति युष्माभिः इति। अतः रिक्तस्थाने युष्माभिः इति पदं पूरयामः। अत्र प्रथमान्तकर्मपदं किम्? अत्र प्रथमान्तकर्मपदम् अस्ति प्रशस्तः मार्गः इति। अतः प्रशस्तः मार्गः इति पदं रिक्तस्थाने लिखामः। अधुना विधिलिङ्गक्रियापदस्य स्थाने तव्यत्प्रत्ययस्य प्रयोगं कृत्वा पुनः वाक्यानि लिखामः। अत्र कर्मवाच्यस्य वाक्यानि सन्ति, अपि च क्रियापदानि विधिलिङ्गस्य सन्ति। एतानि वाक्यानि अधुना कर्मवाच्ये परिवर्तयामः। अपि च क्रियापदानि तव्यत्प्रत्ययान्तानि लिखामः। यथा पीयूषः पाठं पठेत्
इति वाक्यं वर्तते। अधुना एतत् वाक्यं कर्मवाच्ये लिखामः। कर्मवाच्ये कर्तृपदं तृतीया विभक्तौ भवति, कर्मपदं च प्रथमा विभक्तौ भवति। पीयूषः इति कर्तृपदस्य तृतीया विभक्तिः भवति पीयूषेण इति। पाठम् इति कर्मपदस्य प्रथमा विभक्तिः भवति पाठः इति। तव्यत्प्रत्ययस्य क्रियापदं योजयित्वा अधुना वाक्यं भवति पीयूषेण पाठः पठितव्यः इति। एवमेव अन्यानि वाक्यानि अपि पश्यामः। विजया भोजनं कुर्यात् इति वाक्यं वर्तते। अस्य तव्यत्प्रत्यययुक्तं वाक्यं किं भवति? अस्य तव्यत्प्रत्यययुक्तं वाक्यं भवति विजयया भोजनं कर्तव्यम् इति। सः गुरुं नमेत् इति वाक्यं वर्तते। अस्य तव्यत्प्रत्यययुक्तं वाक्यं किं भवति? अस्य तव्यत्प्रत्यययुक्तं वाक्यं भवति तेन गुरुः नन्तव्यः। बालिकाः उद्याने क्रीडेयुः इति वाक्यं वर्तते। अस्य तव्यत्प्रत्यययुक्तं वाक्यं किं भवति? अस्य तव्यत्प्रत्यययुक्तं वाक्यं भवति बालिकाभिः उद्याने क्रीडितव्यम्। जनाः प्रधानमन्त्रिकोषे धनं यच्छेयुः इति वाक्यं वर्तते। अस्य तव्यत्प्रत्यययुक्तं वाक्यं किं भवति? अस्य तव्यत्प्रत्यययुक्तं वाक्यं भवति जनैः प्रधानमन्त्रिकोषे धनं दातव्यम् इति। वयं पुस्तकानि पठेम इति वाक्यं वर्तते। अस्य तव्यत्प्रत्यययुक्तं वाक्यं किं भवति? अस्माभिः पुस्तकानि पठितव्यानि इति। यूयं समाचारपत्राणि पश्येत इति वाक्यं वर्तते। अस्य तव्यत्प्रत्यययुक्तं वाक्यं किं भवति? अस्य तव्यत्प्रत्यययुक्तं वाक्यं भवति युष्माभिः समाचारपत्राणि द्रष्टव्यानि इति। मित्राणि, अधुना अधोलिखितानि वाक्यानि पठामः, अवगच्छामः च। बालकैः जन्तुशाला द्रष्टव्या। बालकैः जन्तुशाला दर्शनीया। त्वया पाठः स्मर्तव्यः। त्वया पाठः स्मरणीयः। मया पत्रं लेखितव्यम्। मया पत्रं लेखनीयम्। अत्र अस्माभिः किमवगतम्? द्रष्टव्या, स्मर्तव्यः, लेखितव्यम् इत्येतेषु पदेषु तव्यत्प्रत्ययः अस्ति। दर्शनीया, स्मरणीयः, लेखनीयम् इत्येतेषु पदेषु अनीयर् प्रत्ययः अस्ति। अतः अत्र अवगतम् यत् तव्यत्प्रत्ययस्य स्थाने अनीयर् प्रत्ययस्य अपि प्रयोगः भवति इति। अधुना अधोलिखितेषु वाक्येषु तव्यत् अनीयर् प्रत्ययस्य प्रयोगं कृत्वा पुनः तानि वाक्यानि लिखामः। अवधातव्यम् यत् तव्यत् अनीयर् प्रत्ययस्य वाक्यं कर्मवाच्ये, भाववाच्ये च भवति। उदाहरणं यथा सः अत्र प्रवेशं न कुर्यात् इति वाक्यं वर्तते। अस्य वाक्यस्य तव्यत् अथवा अनीयर् प्रत्ययस्य प्रयोगं कृत्वा वाक्ये एवं भवतः। तव्यत् प्रत्ययस्य वाक्यं तेन अत्र प्रवेशः न कर्तव्यः इति। अनीयर् प्रत्ययस्य वाक्यं तेन अत्र प्रवेशः न करणीयः इति। दर्शकाः पशून् न पीडयेयुः
इति द्वितीयं वाक्यं वर्तते। अस्य तव्यत्प्रत्ययस्य वाक्यं दर्शकैः पशवः न पीडयितव्याः। अस्य अनीयर्प्रत्ययस्य वाक्यं दर्शकैः पशवः न पीडनीयाः। पथिकः बस्यानात् हस्तं बहिः न कुर्यात् इति वाक्यं वर्तते। अस्य तव्यत्प्रत्ययस्य वाक्यं पथिकेन बस्यानात् हस्तः बहिः न कर्तव्यः। अनीयर्प्रत्ययस्य वाक्यं पथिकेन बस्यानात् हस्तः बहिः न करणीयः। गोविन्दः ग्रन्थालये ग्रन्थम् उच्चैः न पठेत् इति वाक्यं वर्तते। अत्र तव्यत्प्रत्ययस्य वाक्यं गोविन्देन ग्रन्थालये ग्रन्थः उच्चैः न पठितव्यः इति। अस्य अनीयर्प्रत्ययस्य वाक्यं गोविन्देन ग्रन्थालये ग्रन्थः उच्चैः न पठनीयः इति। अधुना अधोलिखितवाक्येषु तव्यत्प्रत्ययस्य स्थाने अनीयर्प्रत्ययस्य प्रयोगः करणीयः। यथा छात्रैः पाठः पठितव्यः इति वाक्यं तव्यत्प्रत्ययान्तं वर्तते। अधुना तव्यत्प्रत्ययस्य स्थाने अनीयर्प्रयोगं कुर्मः। अनीयर्प्रत्यययुक्तं वाक्यं भवति छात्रैः पाठः पठनीयः इति। एवमेव अन्येषु वाक्येषु अपि भवति मालाकारेण पुष्पाणि चेतव्यानि इति वाक्यं वर्तते। अस्य अनीयर्प्रत्यययुक्तं वाक्यं भवति मालाकारेण पुष्पाणि चयनीयानि। कथाकारेण कथा कथयितव्या। अस्य अनीयर्प्रत्यययुक्तं वाक्यं किम्? अस्य अनीयर्प्रत्यययुक्तं वाक्यं भवति कथाकारेण कथा कथनीया। अस्माभिः गुरवः सदा पूजयितव्याः। अस्य अनीयर्प्रत्यययुक्तं वाक्यं किं भवति? अस्य अनीयर्प्रत्यययुक्तं वाक्यं भवति अस्माभिः गुरवः सदा पूजनीयाः। त्वया कुमार्गः त्यक्तव्यः। अस्य अनीयर्प्रत्यययुक्तं वाक्यं भवति त्वया कुमार्गः त्यजनीयः। सर्वैः महापुरुषाणां चरितानि स्मर्तव्यानि। अस्य अनीयर्प्रत्यययुक्तं वाक्यं भवति सर्वैः महापुरुषाणां चरितानि स्मरणीयानि। अवधातव्यं यत् तव्यत् अथवा अनीयर्प्रत्ययस्य वाक्यानि कर्मवाच्ये भाववाच्ये वा भवन्ति। अधुना अनीयर्प्रत्ययस्य स्थाने तव्यत्प्रत्ययस्य प्रयोगः करणीयः। यथा प्रातः उद्याने भ्रमणीयम् इति वाक्यं वर्तते। भ्रमणीयम् इति पदे अनीयर्प्रत्ययः अस्ति। अधुना अनीयर्प्रत्ययस्य स्थाने तव्यत्प्रत्ययस्य प्रयोगं कुर्मः। तव्यत्प्रत्यययुक्तं वाक्यं भवति प्रातः उद्याने भ्रमितव्यम् इति। एवमेव अन्येषु वाक्येषु अपि भवति। नृपेण प्रजाः पालनीयाः इति अनीयर्प्रत्यययुक्तं वाक्यं वर्तते। अस्य तव्यत्प्रत्यययुक्तं वाक्यं वर्तते नृपेण प्रजाः पालयितव्याः इति। त्वया धर्मग्रन्थाः श्रवणीयाः इति अग्रिमं वाक्यं वर्तते। अस्य तव्यत्प्रत्यययुक्तं वाक्यं किं भवति? त्वया धर्मग्रन्थाः श्रोतव्याः इति। अस्माभिः अपरेषां गुणाः एव अनुकरणीयाः इति अग्रिमं वाक्यं वर्तते।
अस्य तव्यत् प्रत्यययुक्तं वाक्यं किं भवति? अस्य तव्यत् प्रत्यययुक्तं वाक्यं भवति अस्माभिः अपरेषां गुणाः एव अनुकर्तव्याः इति। कृषकैः पशवः स्नेहेन रक्षणीयाः इति अग्रिमं वाक्यं वर्तते। अस्य तव्यत् प्रत्यययुक्तं वाक्यं किं भवति? कृषकैः पशवः स्नेहेन रक्षितव्याः इति। छात्रैः प्रातः उत्थाय ईशः स्मरणीयः इति अग्रिमं वाक्यं वर्तते। अस्य तव्यत् प्रत्यययुक्तं वाक्यं किं भवति? छात्रैः प्रातः उत्थाय ईशः स्मर्तव्यः इति। अधुना अधोलिखितेषु वाक्येषु कोष्ठकनिर्दिष्टैः उचितपदैः रिक्तस्थानानि पूरयामः। प्रथमं वाक्यं वर्तते बालिकाभिः राष्ट्रगीतम्। अस्मिन् वाक्ये क्रियापदं नास्ति। कोष्ठके गै इति धातुः तव्यत् प्रत्ययः च प्रदत्तः अस्ति। अनयोः एकं पदं भवति गातव्यम् इति। अतः रिक्तस्थाने गातव्यम् इति पदं पूरयामः। द्वितीयं वाक्यं वर्तते छात्रैः पालनीयाः। अस्मिन् वाक्ये कर्मपदं नास्ति। कोष्ठके उपदेश इति कर्मपदं दत्तम् अस्ति। अत्र कर्मपदस्य बहुवचनम् अपेक्षितम् अस्ति। उपदेश इति पदस्य बहुवचनं भवति उपदेशाः। अधुना रिक्तस्थाने उपदेशाः इति पदं पूरयामः। तृतीयं वाक्यं वर्तते शुद्धं जलं पातव्यम्। अस्मिन् वाक्ये कर्तृपदं नास्ति। कोष्ठके युष्मद् इति शब्दः दत्तः अस्ति। अत्र युष्मद् शब्दस्य तृतीयाविभक्तेः बहुवचनस्य रूपम् अपेक्षितम् अस्ति। युष्मद् शब्दस्य तृतीयाविभक्तेः बहुवचनस्य किं रूपं भवति? युष्मद् शब्दस्य तृतीयाविभक्तेः बहुवचनस्य रूपं भवति युष्माभिः। अधुना रिक्तस्थाने युष्माभिः इति पदं पूरयामः। चतुर्थं वाक्यं वर्तते मुनिभिः करणीयम् इति। अस्मिन् वाक्ये कर्मपदम् अपेक्षितम् अस्ति। कोष्ठके तपस् इति सकारान्तः नपुंसकलिङ्गः शब्दः दत्तः अस्ति। तपस् शब्दस्य प्रथमाविभक्तेः एकवचनस्य रूपं भवति तपः इति। अधुना रिक्तस्थाने तपः इति पदं पूरयामः। पञ्चमं वाक्यं वर्तते न्यायाधीशेन न्यायः। अस्मिन् वाक्ये क्रियापदं नास्ति। कोष्ठके कृ धातुः अनीयर् प्रत्ययः च प्रदत्तः अस्ति। कृ धातोः अनीयर् प्रत्यययोजनेन किं रूपं भवति? कृ धातोः अनीयर् प्रत्यययोजनेन रूपं भवति करणीयः। अधुना रिक्तस्थाने करणीयः इति पदं पूरयामः। षष्ठं वाक्यं वर्तते पाठः लेखनीयः। अस्मिन् कर्तृपदं नास्ति। कोष्ठके भवत् इति शब्दस्य स्त्रीलिङ्गपदम् अत्र अपेक्षितम् अस्ति। भवत् इति शब्दस्य स्त्रीलिङ्गतृतीयाविभक्तेः एकवचनस्य रूपं किं भवति? भवत् इति शब्दस्य स्त्रीलिङ्गतृतीयाविभक्तेः एकवचनस्य रूपं भवति भवत्या इति। अधुना रिक्तस्थाने भवत्या इति पदं पूरयामः। सप्तमं वाक्यं वर्तते विद्वद्भिः कविताः। अस्मिन् वाक्ये क्रियापदम् अपेक्षितम् अस्ति।
कोष्ठके रच् इति धातुः अनीयर् इति च प्रत्ययः प्रदत्तः अस्ति। रच् धातोः अनीयर् प्रत्यययोजनेन किं रूपं भवति? रच् धातोः अनीयर् प्रत्यययोजनेन रूपं भवति रचनीयाः इति। अधुना रिक्तस्थाने रचनीयाः इति पदं पूरयामः। अष्टमं वाक्यं वर्तते अस्माभिः आरोपयितव्याः। अस्मिन् वाक्ये किं पदं नास्ति? अस्मिन् वाक्ये कर्मपदं नास्ति। कोष्ठके लता इति पदं दत्तम् अस्ति। अत्र आरोपयितव्याः इति क्रियापदस्य आधारेण लता इति शब्दस्य प्रथमाविभक्तेः बहुवचनरूपम् आवश्यकं वर्तते। लता इति शब्दस्य प्रथमाविभक्तेः बहुवचनरूपं भवति लताः इति। अतः रिक्तस्थाने लताः इति कर्मपदं पूरयामः। नवमं वाक्यं वर्तते पत्रवाहकेन पत्राणि। अस्मिन् वाक्ये किं पदम् अपेक्षितम् अस्ति? अस्मिन् वाक्ये क्रियापदम् अपेक्षितम् अस्ति। कोष्ठके आ उपसर्गपूर्वकनी धातुः तव्यत्प्रत्ययः च दत्तः अस्ति। आ उपसर्गपूर्वकं नी धातोः तव्यत्प्रत्यययोजनेन रूपं भवति आनेतव्यानि। अतः आनेतव्यानि इति पदं रिक्तस्थाने पूरयामः। दशमं वाक्यं वर्तते प्रजाः पालनीयाः। अत्र कर्तृपदं नास्ति। कोष्ठके राजन् इति पदं प्रदत्तम् अस्ति। अत्र राजन् शब्दस्य तृतीयाविभक्तेः एकवचनम् अपेक्षितम् अस्ति। राजन् शब्दस्य तृतीयाविभक्तेः एकवचनस्य रूपं भवति राज्ञा। अतः रिक्तस्थाने राज्ञा इति पदं पूरयामः। एकादशं वाक्यं वर्तते पुत्राः पुत्र्यः च पाठनीयाः। अत्रापि कर्तृपदं नास्ति। कोष्ठके पितृ इति शब्दः प्रदत्तः अस्ति। पितृशब्दस्य तृतीयाविभक्तेः एकवचनस्य रूपं किम्? पितृशब्दस्य तृतीयाविभक्तेः एकवचनस्य रूपं भवति पित्रा। अतः रिक्तस्थाने पित्रा इति पदं पूरयामः। अग्रिमं वाक्यं वर्तते कृषकैः स्नेहेन रक्षणीयाः। अस्मिन् कर्मपदं नास्ति। कोष्ठके कर्मपदं वर्तते पशु। पशुशब्दस्य प्रथमाविभक्तेः बहुवचनस्य रूपं किं भवति? पशुशब्दस्य प्रथमाविभक्तेः बहुवचनस्य रूपं भवति पशवः। अतः रिक्तस्थाने पशवः इति पदं पूरयामः। अत्र अवधातव्यं यत् तव्यत् अनीयर् प्रत्ययान्तपदानि विशेषणरूपेण अपि प्रयुज्यन्ते। यथा अहो कीदृशं रमणीयम् उद्यानम्। अहो एषा द्रष्टव्या नगरी। प्रथमे वाक्ये रमणीयम् इति पदम् अनीयर् प्रत्ययान्तपदं वर्तते। अत्र रमणीयम् इति पदम् उद्यानम् इति पदस्य विशेषणं वर्तते। द्वितीये वाक्ये द्रष्टव्या इति पदं तव्यत्प्रत्ययान्तपदं वर्तते। द्रष्टव्या इति पदं नगरी इति पदस्य विशेषणं वर्तते। एवमेव अन्येषु वाक्येषु अपि प्रयोक्तुं शक्यते इति। अधुना कस्तम्भे विशेषणानि खस्तम्भे विशेष्यानि सन्ति। तेषाम् उचितमेलनं कुर्मः। अवधातव्यं यत् विशेष्यस्य यत् लिङ्गं यत् वचनं या च विभक्तिः भवति तत् लिङ्गं तत् वचनं सा च विभक्तिः
विशेषणस्य अपि भवति। कस्तम्भे एतानि विशेषणानि सन्ति। रमणीया, आचरणीयं, पालनीयानाम्, उल्लेखनीयायाः, दर्शनीयेषु, चयनीयानि, पूजनीया, रक्षणीयायै, श्रवणीयं, पठनीयाभ्याम् इति। खास्तम्भे एतानि विशेष्यानि सन्ति। पुष्पाणि, अश्वानां, गीतं, माता, सृष्टिः, पुस्तकाभ्यां, पर्यटनस्थलेषु, कर्म, कथायाः, मातृभूम्यै इति। अधुना विशेषणानि विशेष्यपदैः सह मेलयामः। प्रथमं विशेष्यं वर्तते पुष्पाणि इति। पुष्पाणि इति पदं नपुंसकलिङ्गे प्रथमाविभक्तेः बहुवचने च अस्ति। अतः अस्य विशेषणमपि नपुंसकलिङ्गस्य प्रथमाविभक्तेः बहुवचनस्य एव अपेक्षितम् अस्ति। कस्तम्भे नपुंसकलिङ्गस्य प्रथमाविभक्तेः बहुवचनस्य पदं वर्तते चयनीयानि इति। अतः पुष्पाणि इति विशेष्यस्य मेलनं चयनीयानि इति विशेषणेन सह कुर्मः। द्वितीयं विशेष्यं वर्तते अश्वानाम् इति। अश्वानाम् इति पदे षष्ठीविभक्तेः बहुवचनम् अस्ति। अतः विशेषणम् अपि षष्ठीविभक्तेः बहुवचनस्य एव अपेक्षितम् अस्ति। कस्तम्भे षष्ठीविभक्तिबहुवचनान्तं पदं वर्तते पालनीयानाम् इति। अधुना अश्वानाम् इति विशेष्यपदेन सह पालनीयानाम् इति विशेषणं मेलयामः। तृतीयं विशेष्यं वर्तते गीतम् इति। अस्य विशेष्यस्य विशेषणं किं वर्तते? अस्य विशेषणं वर्तते श्रवणीयम्। अधुना गीतम् इति विशेष्यपदेन सह श्रवणीयम् इति विशेषणं मेलयामः। चतुर्थं विशेष्यं वर्तते माता। अस्य विशेष्यस्य विशेषणं किं वर्तते? अस्य विशेष्यस्य विशेषणं वर्तते पूजनीया। अधुना माता इति विशेष्यपदेन सह पूजनीया इति विशेषणपदं मेलयामः। पञ्चमं विशेष्यं वर्तते सृष्टिः। अस्य विशेष्यस्य विशेषणं किम्? अस्य विशेष्यस्य विशेषणं वर्तते रमणीया। अधुना सृष्टिः इति विशेष्येण सह रमणीया इति विशेषणं मेलयामः। षष्ठं विशेष्यं वर्तते पुस्तकाभ्याम्। अस्य विशेष्यस्य विशेषणं किं वर्तते? अस्य विशेष्यस्य विशेषणं वर्तते पठनीयाभ्याम्। अधुना पुस्तकाभ्यां विशेष्येण सह पठनीयाभ्याम् इति विशेषणं मेलयामः। सप्तमं विशेष्यं वर्तते पर्यटनस्थलेषु। अस्य विशेष्यस्य विशेषणं किं वर्तते? अस्य विशेष्यस्य विशेषणं वर्तते दर्शनीयेषु। अधुना पर्यटनस्थलेषु इति विशेष्येण सह दर्शनीयेषु इति विशेषणं मेलयामः। अष्टमं विशेष्यं वर्तते कर्म। अस्य विशेष्यस्य विशेषणं किं वर्तते? अस्य विशेष्यस्य विशेषणं वर्तते आचरणीयम्। अधुना कर्म इति विशेष्येण सह आचरणीयम् इति विशेषणं मेलयामः। नवमं विशेष्यं वर्तते कथायाः। अस्य विशेष्यस्य विशेषणं किं वर्तते? अस्य विशेष्यस्य विशेषणं वर्तते उल्लेखनीयायाः। अधुना कथायाः इति विशेष्येण सह उल्लेखनीयायाः इति विशेषणं मेलयामः। दशमं विशेष्यं वर्तते मातृभूम्यै। अस्य विशेष्यस्य विशेषणं किं वर्तते?
रक्षणीयायै। अधुना मातृभूम्यै इति विशेष्येण सह रक्षणीयायै इति विशेषणं मेलयामः। मित्राणि, अस्मिन् भागे अस्माभिः अधीतं यत् तव्यत् अनीयर् प्रत्ययौ हिन्दीभाषायाः चाहिये इति अर्थं प्रकटयतः तव्यत् अनीयर् प्रत्ययौ कर्मवाच्ये अथवा भाववाच्ये प्रयुज्यते। कर्मवाच्ये कर्तृपदं तृतीया विभक्तौ, कर्मपदं च प्रथमा विभक्तौ भवति। क्रियायाः लिङ्गं वचनं च प्रथमान्तकर्मपदानुसारमेव भवति। भाववाच्ये तु कर्म न भवति। क्रियापदं तु सदा नपुंसकलिङ्गस्य एकवचने भवति। तव्यत् अनीयर् प्रत्ययौ विशेषणरूपेण अपि प्रयुज्येते इति। एवं चतुर्थाभ्यासस्य प्रथमः भागः समाप्तः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।